श्री बगलामुखी कवचं श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी। उदरं नाविदेशं च पातु नित्यं परात्परा। परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे। पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीरुद्रयामले बगलामुखे कवचं श्रीबगलामुखे देव्यार्पणमस्तु। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी। उदरं नाविदेशं च पातु नित्यं परात्परा। परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे। पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः। कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीरुद्रयामले बगलामुखे कवचं श्रीबगलामुखे देव्यार्पणमस्तु। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवे प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी उदरं नाविदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी श्रीविद्यासमयो पातु मातंगी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीरुद्रयामले बगलामुखे कवचं श्रीबगलामुखे देव्यार्पणमस्तु। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवे प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी। उदरं नाविदेशं च पातु नित्यं परात्परा। परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्यासमयो पातु मातंगी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। संदेहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीरुद्रयामले बगलामुखे कवचं श्रीबगलामुखे देव्यार्पणमस्तु। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी। उदरं नाविदेशं च पातु नित्यं परात्परा। परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्यासमयो पातु मातंगी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। संदेहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीरुद्रयामले बगलामुखे कवचं श्रीबगलामुखे देव्यार्पणमस्तु। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्री बगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी। उदरं नाविदेशं च पातु नित्यं परात्परा। परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे। पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेद् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीरुद्रयामले बगलामुखे कवचं श्रीबगलामुखे देव्यार्पणमस्तु। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी। उदरं नाविदेशं च पातु नित्यं परात्परा। परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे। पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेद् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात्। भक्तियुक्तस्य पार्वती श्रीरुद्रयामले बगलामुखी कवच श्रीबगलामुखी देव्यार्पणमस्तु। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी उदरं नाविदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी श्रीविद्यासमयो पातु मातंगी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा संदेहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीरुद्रयामले बगलामुखी कवचं श्रीबगलामुखी देव्यार्पणमस्तु। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी उदरं नाविदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी श्रीविद्यासमयो पातु मातंगी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे। पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीरुद्रयामले बगलामुखे कवचं श्रीबगलामुखे देव्यार्पणमस्तु। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी उदरं नाविदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी श्रीविद्यासमयो पातु मातंगी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीरुद्रयामले बगलामुखे कवचं श्रीबगलामुखे देव्यार्पणमस्तु। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा ॐ ह्रीं ॐ ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वां धरा पातु कण्ठं मे बगलामुखी। उदरं नाविदेशं च पातु नित्यं परात्परा। परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे। पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मनमुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं। पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा। महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीरुद्रयामले बगलामुखे कवचं श्रीबगलामुखे देव्यार्पणमस्तु।